नमस्ते मित्राणि। अद्य मम पुरतः अस्माकं संस्कृतभारतेः अखिलभारतीयप्रमुखाः सन्ति। ते किञ्चित् अस्मान् उद्दिश्य किञ्चित् सम्भाषयन्ति, वयं शृणुमः। नमस्ते महोदय। नमस्ते। महोदय, किञ्चित् सर्वे पृच्छन्तः सन्ति संस्कृतं किमर्थं पठनीयम् इति, अतः किमपि वदन्ति वा तस्य विषये? संस्कृतपठनम् अस्माकं कर्तव्यमस्ति, अतः पठनीयं। यथा सर्वेपि भोजनं तु कुर्वन्ति, दन्तधावनं कुर्वन्ति, एवं स्वस्य कार्याणि तु कुर्वन्ति, तद् विना जीवितुं न शक्यते। तथा श्वासोच्छ्वासं कुर्वन्ति, तथैव संस्कृतकार्यं करणीयं। कारणं तद् अस्माकमस्ति, तत्र अन्य कोऽपि प्रश्नः एव नास्ति इति वस्तुतया अस्ति। महोदय, केचन इदानीं संस्कृतं पठन्ति, ते यदा नाम यः कोऽपि पृच्छति चेत् किं करोति, किं पठति इति चेत् संस्कृतं पठामि इति वदने एव तेषां लज्जा अनुभूयते, अतः तद्विषये किं वदन्ति? तद् वस्तुतया अस्माकं स्वाभिमानस्य न्यूनता कारणेन तदा अस्माभिः बहिरागन्तव्यं। तावदेव सः धैर्येण वक्तव्यं, सत्यं तदस्ति। तद् आरम्भे तु केचन न वदन्ति, परन्तु एवं केचन धैर्येण कुर्वन्ति, अनन्तरं सर्वं तस्य स्वीकार्यता भविष्यति। लोके सर्वमपि तथैव अस्ति। किमपि एकस्मिन् दिने सर्वे अङ्गीकृतवन्तः इति नास्ति, परन्तु यदि केचन तद् सम्यक् ज्ञात्वा तदर्थं कार्यं कुर्वन्ति, तदर्थं जीवन्ति, तर्हि जनाः अङ्गीकुर्वन्ति क्रमेण। तदा तद् धैर्यं करणीयम्। अद्यतन युवततेः कर्तव्यम् अस्ति संस्कृतस्य पुनरानयनार्थं प्रयत्नः। अतः तद् निश्चयेन आवश्यकमपि अस्ति। इदानीं पश्यतु, विश्वे यत् ज्ञानम् अस्ति तस्य अत्यधिकं प्रतिशतं 75% संस्कृतभाषायाम् एव अस्ति। एतत् केवलं संस्कृतज्ञाः वयं न वदामः, अन्ये लोकेन अङ्गीकृतमस्ति। अतः एव इदानीं विदेशेषु अपि यूरोपियन् देशेषु सर्वत्र संस्कृतं पठितुं ते प्रयत्नं कुर्वन्तः सन्ति। अद्य आरभ्य बहुकालतः प्रयत्नः अस्ति, कारणं तत्र ज्ञानमस्ति इति कारणेन। अतः तस्य लोकोपकारार्थं तस्य वितरणं युवजनतायाः कर्तव्यम्। अतः अधिकं संस्कृतं पठनीयं, संस्कृतकार्याय अधिकः समयः अपि देयः। विशिष्य युवानः भवत्सदृशाः निश्चयेन वर्षद्वयं वा संस्कृताय यच्छन्तु, करणीयम्। अनन्तरं पुनः चिन्तयामः, पूर्णसमयं तदर्थं किञ्चित् दातव्यम्। धन्यवादः महोदय, भवतां वचनं श्रुत्वा किञ्चित् प्रोत्साहः लब्धः।